नमस्ते स्वागतम् अत्र भवतां वार्ता संस्कृते कार्यक्रमेऽस्मिन् इयमत्र विजयश्री आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी उत्तरप्रदेश मुख्यमन्त्री योगी आदित्यनाथं च अवमाननं कृते प्रक्रमे केन्द्रसर्वकारः विशदांशः अपृच्छत्। पाठ्यपुस्तकपादकीरूपेण उपाभ्यां चित्राणि विरचितानि। विषयेऽस्मिन् पालक्काडस्य डयट् प्राधिकरणाय केन्द्रे शिक्षामन्त्रालयेन विशदांशम् अपृच्छत्। सीमा प्रदेशे संक्रमः अनुवर्तिते काले भविष्यमाने ब्रिक्स शिखर समावेशे प्रधानमंत्री श्री नरेन्द्र मोदी वर्यः चीनी राष्ट्रपतिः शी जिनपिंग च भागं करिष्यति। दृश्यश्रव्य प्रणालिका द्वारा भवति समावेशः। कोरोना प्रतिरक्षण विषयकम् आतंकवाद प्रतिरक्षण प्रक्रमः च समावेशस्य अस्य मुख्य कार्यसूची भविष्यति। भारते कोरोना बाधितानां संख्यायां न्यूनता दृश्यते। प्रतिदिनं रोगबाधितानां गणनायां 30,000 इति न्यूनम् अभवत्। 24 होराभ्यन्तरे 64,129,000 जनेभ्यः रोगबाधा आवेदिता। अनेन आहत्य रोगग्रस्तानां संख्या 1,90,274,088 लक्षं जातम्। बेंगलूरु राज्ये प्रवर्ते व्यवहार संबंधी अभियोगे बिनीश कोटियेरी इत्यस्य चालकाय पत्रं प्रेषितं। श्वः परिप्रश्नाय समागन्तुम् आदेशः विदत्तः। बिनीशस्य वित्तकोश अभिलेखासु अनूप कुट्टप्पः अपि धनं प्रेषितवान् इति एन्फोर्स्मेण्ट् विभागेन सूचितम्। बिलीवर्स् ईसबीय देवालये प्रवृत्तायाः संशोधनायाः पश्चात् केपी योहनान् इत्यस्मै आयकरविभागः आह्वानपत्रं प्रेषितवान्। योहनानः सोमवासरे समागन्तुं पत्रेऽस्मिन् निरदिशत्। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेश मुख्यमन्त्री योगी आदित्यनाथं च अवमाननं कृते प्रक्रमे केन्द्रसर्वकारः विशदांशः अपृच्छत्। पाठ्यपुस्तके पादकीरूपेण उपाभ्यां चित्राणि विरचितानि। विषयेऽस्मिन् पालक्काडस्य डयट् प्राधिकरणाय केन्द्रशिक्षामन्त्रालयेन विशदांशम् अपृच्छत्। पाठ्यांशाः मावो अनुकूल प्रकाशने विद्यन्ते। सीमा प्रदेशेषु संग्रामे अनुवर्तिते काले ब्रिक्स शिखर समावेशस्य 12 घट्ट अद्य भविष्यति। दृश्यश्रव्य प्रणालिका द्वारा भविष्यमाने समावेशे अस्मिन् प्रधानमन्त्री नरेन्द्र मोदी वर्यः चीना राष्ट्रपतिः शी जिनपिंग च भागं विधास्यते। एवं च कार्यक्रमेऽस्मिन् ब्रजील दक्षिणाफ्रिका इति राष्ट्रद्वयोः प्रतिनिधयश्च कार्यक्रमेऽस्मिन् भागं विधास्यन्ति। कोरोना प्रतिरक्षणकार्याणि आतंकवाद प्रतिरक्षणकार्याणि च समावेशस्य अस्य कार्यसूची भविष्यति। ब्रिक्स समावेशे अस्मिन् तृतीयवारमेव भारतम् अध्यक्षत्वं करिष्यति। वैश्विकराष्ट्रान् विभीषणजाले निबद्धित कोरोना विषाणोः अनुसंक्रमणे एकः संवत्सरः अधिगतः। आदौ चीना राष्ट्रे विषाणोः सान्निध्यं परिदृष्टं। पश्चात् अशेषे विश्वे अनुसंक्रमणं प्रवर्तम्। 5,कोट्यधिकाः जनाः अनुसंक्रमणेन अनेके रोगग्रस्ताः अभवन्। 13 लक्षाधिकानां मानवानां मृत्युरपि अनुसंक्रमणेन अनेन सम्प्रवृत्तः। विश्वराष्ट्रेषु प्रतिसन्धिं प्रतिनीत कोरोनानुसंक्रमणं चीना राष्ट्रे एव प्रथमतया अनौद्योगिकरूपेण स्थिरीकृतं। प्रतिरक्षणप्रक्रमाणि स्वीक्रियते चेदपि अनुसंक्रमणस्य निवारणं कर्तुं न शक्यते। दक्षिणचीना मॉर्निंग पोस्ट वृत्तान्तांशानुसारं प्रगत नवंबर मासे 17 दिनाङ्के एव कोरोना अनुबाधा स्थिरीकृता। विश्वस्वास्थ्यसंस्थायाः नेतृत्वे डिसेम्बर मासे अनुसंक्रमणोऽयम् औद्योगिकतया स्थिरीकृतं। किन्तु चीनायां कोरोना अनुसंक्रमणं प्रवृत्तम्। जनवरी मासे कोविड-19 इति नाममपि प्रदत्तम्। भारते प्रथमतया त्रिशिवपेरूरे एव कोरोना अनुबाधा स्थिरीकृता। कोट्यधिकाः जनाः अनुग्रस्ताः अभवन्। सञ्चाररोधः जीवनस्य अंशः भवति। सीमाप्रदेशानि कीलितानि। एकान्तवासं, जागृता निदेशप्रदेशः, मुखावरणम्, एंटीजन, सैनिटाइजर इत्यादयः मानवसहजः भवति। प्रतिरक्षण औषधस्य गवेषणे भवति आविश्वं। साहचर्येऽस्मिन् अनुव्यापनमपि अनुवर्तते। वार्तादलं जनम्। भारते कोरोना बाधितानां संख्यायां न्यूनता दृश्यते। प्रतिदिनं रोगबाधितानां गणनायां 30,000 इति न्यूनम् अभवत्। 24 होराभ्यन्तरे 64,129,000 जनेभ्यः रोगबाधा आवेदिता।
अनेन हत्या रोगग्रस्तानां संख्या 1,92,270,488 लक्षं जातम्। कालेऽस्मिन् रोगविमुक्तवक्तानां संख्यायाम् अपि वर्धना दृश्यते। एतावता 90,000,280 लक्षाधिकाः जनाः रोगविमुक्तिं प्राप्तवन्तः। केरलराज्ये कोरोना रुग्णानां संख्यायां न्यूनता दृश्यते इति स्वास्थ्यविभागेन सूचितं। गतदिवसे केवलं 10,17,200 जनेभ्यः एव रोगबाधा स्थिरीकृता, परन्तु संशोधनायाः गणनायां न्यूनता जाता इत्यतः एव रोगग्रस्तानां संख्यायां न्यूनता दृश्यते इति आरोपणानि च विद्यन्ते। विरामदिनहेतुना राज्ये कोरोना संशोधनायां न्यूनता वर्तते। ह्यः 1,40,100,पंचविंशतिसहस्र रक्ताणुः एव संशोधयते, किन्तु प्रगतवासरद्वयस्य गणना तु न्यूना एव इति स्वास्थ्यविभागानां मतं। प्रगत अक्टोबर् मासे रोगग्रस्तानां संख्यायां वर्धना परिदृष्टा, किन्तु नवम्बर् मासे टेस्ट् पॉजिटिविटी संख्यायां न्यूनता अभवत्। रुग्णानां संख्यायां न्यूनता अस्ति चेदपि इतोपि जाग्रता पालनीयमित्यपि स्वास्थ्यविभागेन सूचितम्। प्रतिरक्षणप्रक्रमेषु अवधानं वर्तते चेत् द्वितीयघट्टव्यापनमपि भविष्यति इति सूचना अपि प्राप्ता। तद्देशनिर्वाचनस्य भागतया अनुसङ्क्रमणं वर्धयते इति स्वास्थ्यविभागस्य मतं। शबरिगिरौ अपि कोरोना प्रतिरक्षणप्रक्रमः कर्कशरीत्या पालनीयम् इत्यपि स्वास्थ्यविभागेन सर्वकारं प्रति सूचना प्रदत्ता। वार्तादलं जनम्। उत्तरकेरले 13,600 जनेभ्यः कोरोना अनुबाधा स्थिरीकृता। रोगग्रस्तेषु अधिकाः कोळिकोड जनपदे विद्यमानाः भवन्ति। कासरगोड वयनाड जनपदद्वयेपि रोगग्रस्तानां संख्यायां न्यूनता जायते इति विषयमकं समाश्वासं प्रदाति। कोळिकोड जनपदेषु 2,400 जनाः कोरोना विषाणुबाधिताः अभवन्। आहत्य उत्तरकेरले 13,600 जनाः रोगग्रस्ताः अभवन्। कण्णूरे 10,100 जनाः, 64 जनाः कासरगोडे, 37 जनाः वयनाड जनपदेषु विषाणुबाधिताः आसन्। कोळिकोड जनपदे नैके सम्पर्कद्वारा अणुव्यापनं प्रवृत्तम्। कण्णूर जनपदेषु 8, 5 जनाः, कोळिकोड जनपदेषु आहत्य 14 स्वास्थ्यकर्मकराः विषाणुबाधिताः अभवन्। वयनाड मूटिल अभिज्ञेय सारा बीवी, कण्णूर निवासिनः रीनी हरिदासः, तुवक्कुन्न अभिज्ञेयः चीरूटी, पानूर अभिज्ञेयः अबूबकर्, तलश्शेरी अभिज्ञेयः विन्सेंट फ्रांसिस इत्यादयः अनुबाधया अनया मृताः आसन्। 57,500 जनाः, कण्णूरे तु 85,200 जनाः आहत्य 17,100 जनाः मलबारे रोगविमुक्तर्घाः अभवन्। वार्तादलं जनम्। कुवैट् राज्ये कोरोना विषाणुना चिकित्सायां विद्यमानाः 4 मृत्युमुपगताः। अनेन राज्ये कोरोना अनुसङ्क्रमणेन मृत्युमुपगतानां संख्या 2,40,800 अधिगता। नूतनया 89,400 जनेभ्यः रोगबाधा आवेदिता। अनेन राष्ट्रेऽस्मिन् रोगग्रस्तानां जनानां संख्या 37,100,000 अधिगता। 29,800 जनाः स्वस्थीभूताः अभवन्। सम्प्रति 70,800 जनाः चिकित्सायां विद्यन्ते। कोरोना विषाणुं विरुध्य प्रतिरक्षण औषधं सद्यः प्राप्स्यते इति विश्वासे विद्यन्ते विश्वराष्ट्राणि इति विश्वस्वास्थ्यप्राधिकरणस्य अध्यक्षः टेड्रोस् अधनोम् गब्रियेसिसः व्यक्तीकृतवान्। कोरोना विषाणुं विरुध्य जायमानेषु विभिन्नप्रकारेषु अतिप्राधान्यं भवति कोरोना प्रतिरक्षण औषधम् इति सर्वे चिन्तयन्ति, परन्तु कोरोना विषाणोः रोगविमुक्तिः कोरोना प्रतिरक्षण औषधेन शक्यते इति विश्वासः परित्यक्तव्यः इति टेड्रोसः अवदत्। अधुनावपि विभिन्नेषु राष्ट्रेषु कोरोना रुग्णाः वर्धमानः भवन्ति। साहचर्येऽस्मिन् सर्वैः जाग्रता अवलम्बनीया इति अयं सूचितवान्। यूके राष्ट्रे कोविड प्रतिरक्षण औषधं सर्वेभ्यः प्रदातुं न शक्यते इति ब्रिटिश् स्वास्थ्यमन्त्री मैट् हैन्कॉकः व्यक्तीकृतवान्। सर्वेभ्यः प्रतिरक्षण औषधं प्रदातुं कठोरयत्नः अनुष्ठीयमानः भवति। क्रिस्मस् पर्वसमाचरणसर्वे पारस्परिकसम्बन्धः करणीयः इत्यतः नियमपरिवर्तनं करिष्यति। सर्वेषु स्वास्थ्यकेन्द्रेषु अधिकाधिकसंशोधनः करिष्यन्ते इति च स्वास्थ्यमन्त्री मैट् हैन्कॉकः सूचितवान्। प्रधानमन्त्री नरेन्द्रमोदी वर्यस्य सहभागः गेल् नलिकास्थापने कार्ये द्रुतगतिरवाप्तुं सहायको अभूत् इति केरलमुख्यमन्त्री पिणराई विजयः अकथयत्। पद्धत्याः अस्याः सम्पूर्तये प्रधानमन्त्रीवर्याय साहाय्याभ्यर्थनेन पत्रालेखनम् अकरोत् इति च मुख्यमन्त्री अकथयत्। एवं च प्रधानमन्त्रीवर्याय मुख्यमन्त्री पिणराई विजयः निजकार्तज्ञव्यं समर्पितवान्।
എന്ന് കണക്കാക്കി കാത്തിരിപ്പ് തുടങ്ങിയിട്ട് കുറെ മാസങ്ങളായി. അങ്ങനെ ഇത് പൂർത്തിയാകുന്നില്ല. അങ്ങനെ വന്നപ്പോ മുഖ്യമന്ത്രി എന്ന നിലക്ക് പ്രധാനമന്ത്രിക്ക് ഒരു കത്തയച്ചു. ഇതാണ് അവസ്ഥ, നേരിട്ട് ഇടപെടൽ ആവശ്യമുണ്ട് എന്ന് പറഞ്ഞുകൊണ്ട്. അതിന് ഫലമുണ്ടായി. ഗെയിലിന്റെ പ്രധാനപ്പെട്ട ഒരു ഉദ്യോഗസ്ഥൻ ഇവിടെ വന്ന് ക്യാമ്പ് ചെയ്ത് പണി പൂർത്തിയാക്കിയാലേ ഇവിടുന്ന് പോകാവൂ എന്ന നിർദ്ദേശത്തോടെ വന്നു എന്നാണ് ഞാൻ മനസ്സിലാക്കുന്നത്. കത്തിലൂടെ ആവശ്യപ്പെട്ടപ്പോൾ നേരിട്ട് ഇടപെടാൻ തയ്യാറായ പ്രധാനമന്ത്രിയുള്ള കൃതജ്ഞത ഈ ഘട്ടത്തിൽ രേഖപ്പെടുത്തട്ടെ. ശബരിമല മന്ദിരस्य विशिष्टपूजाकार्यक्रमेषु अन्यतमः अस्ति विशिष्टसोपानपूजा। विशिष्टसोपानपूजायै अधिकाधिकधनव्ययः करणीयः भवन्ति। एवं वर्षेभ्यः प्रतिरक्षणा करणीया इति पूजानिमित्तं सम्प्रति 27-द्विसहस्र संवत्सरं यावत् पूजायै पञ्जीकरणं कृतं वर्तते। कालेऽस्मिन् शबरिमला मन्दिरे भक्तजनसम्मर्दः न विद्यते इत्यतः मण्डलमकरसङ्क्रमणकाले अपि सोपानपूजां कर्तुं मन्दिरप्राधिकरणसमित्या निर्णयः स्वीकृतः। शबरिगिरौ प्रमुखपूजायाम् एकं भवति विशिष्टसोपानपूजा। पूर्वमेव एतस्यार्थं पञ्जीकरणं करणीयं। कतिपयवर्षानन्तरमेव अवसरः प्राप्स्यति। मकरमण्डलकाले पूजेयं न अकुर्वन्, किन्तु कोरोना अनुसङ्क्रमणस्य भागतया भक्तजनानां सम्मर्दः न अनुभूयते। अतः विशिष्टसोपानपूजाकार्यक्रमाणि अधुना प्रचलन्ति। अष्टादशगिरीणां देवतानाम् अधिपः भवितुं श्रीभूतनाथस्य दीपाराधनानन्तरं मुख्य अर्चकस्य कण्डरराजीवरस्य नेतृत्वे कार्यक्रमोऽयं सम्प्रवृत्तम्। अष्टादशगिरीणां देवतानां प्रतिष्ठा सोपाने अस्मिन् वर्तन्ते इति सङ्कल्पः। भक्तजनानां समर्पणं भवति पूजा इयम्। अधुना 30 दिनानि विशिष्टसोपानपूजाकार्यक्रमाः अनुवर्तते इति देवस्वं संस्थया सूचितम्। वार्तादलं जनम्। 20-द्विसहस्रतम एवं 21-द्विसहस्रतमवर्षसंवत्सरस्य पुण्यं पूङ्गावनम् इति नाम्नि शबरिमला परिसरेषु क्रियमाणस्य स्वच्छताकार्यक्रमस्य राज्यस्तर उद्घाटनकार्यक्रमः करिकगं चामुण्डीमन्दिरे प्रवृत्तम्। यज्ञाचार्यस्य हरीशचन्द्रशेखरस्य साध्यक्षत्वे प्रवृत्तः कार्यक्रमः अविट्टं तिरुनाळ आदित्यवर्मवर्यः उद्घाटनं कृतवान्। आरक्षक विशिष्टान्वेषणे विभागस्य अधीक्षः के.ई. बैजू गोपकुमार प्रभृताः कार्यक्रमेऽस्मिन् भागम् अभजन्। कृष्णधन संशोधन व्यवहारे एम शिवशंकरेण समर्पित प्रादिभाव्य अभ्यर्थनं जनपद प्रिंसिपल सेक्शन न्यायालयः निराकरोत्। अभियोगः सम्बन्धि प्रमाणांशः अन्वेषण संस्थया न्यायालयं बोधयति इत्यतः अस्मै प्रादिभाव्यं प्रदातुं न शक्यते इति न्यायालयः अवदत्। सुवर्णचौरण आसेदबद्धस्य दूषकस्य शिवशंकरस्य शासनप्राप्ताङ्गिकाय पी वेणुगोपालाय किफ्बी संस्थायाः लेखापरीक्षायां भागं वर्तते इति व्यक्तमभवत्। वेणुगोपालस्य सहभागी सूरी एंड को इति संस्थासु एकवर्षेभ्यः किफ्बी लेखापरीक्षां कुर्वन्ति। अनेन एन्फोर्स्मेंट विभागस्य अन्वेषणं किफ्बी आलक्ष्य प्रवर्तते इति च सूचना विद्यन्ते। सुवर्णचौरण अभियोगस्य भागतया अन्वेषणसंस्थया प्रश्नकरणं कृता शिवशंकरस्य शासनप्राप्ताङ्गिकस्य पी वेणुगोपालस्य भागित्वं वर्तित सूरीको नामक संस्थायां किफ्बी संस्थया आयोजितलेखापरीक्षा कृता। किफ्बी संस्थायाम् 38तम मेलनस्य प्रमाणांश एव विषयोऽयं वर्तते। सुवर्णचारणानुबन्ध्य धनव्यवहारं कृता शासनप्राप्ताङ्गिकः पी वेणुगोपालः संस्थायाः प्रमुखसहभागी भवति। नेपथ्यगृहस्य उपयोगार्थं स्वप्नायाः साहाय्यमपि एतेन क्रियते इति पूर्वमेव अन्वेषण उद्योगस्थाः सूचितवन्तः। किफ्बी संस्थां प्रति सुवर्णचौरण संघस्य दायित्वं किम् इति अन्वेषणं करणीयम् इति भाजादलेन सूचितम्। एतदनन्तरमेव वेणुगोपालस्य दायित्वोपरि अन्वेषणं प्रवृत्तम्। सुवर्णचौरण अभियोगस्य दूषकः किफ्बी पद्धत्याः अङ्गः इति ज्ञातुं शक्यते। विषयोऽयं सर्वकारोपरि आक्षेपः अनुवर्तते। प्रगत एकवर्षाणि यावत् किफ्बी इत्यस्य लेखापरीक्षा वेणुगोपालस्य नेतृत्वे प्रवृत्तः इत्यतः किफ्बी पद्धत्याम् अपि व्यतिलोमः वर्तते वा इति सन्देहे अस्ति ईडी संस्था। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्पद्यते।